ॐ श्री गणेशाय नमः। अथ श्री आदित्यहृदय स्तोत्रम् विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्री अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्री आदित्यहृदय भूतो भगवान् ब्रह्मा देवता। ॐ बीजां रश्मिमतिरीति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकां निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैष समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यां सनातनाम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनां जयावहं जपे नित्यं अक्षयं परमं शिवां सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनां चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम् रश्मिमन्तं समुद्यन्तां देवासुरनमस्कृतां पूज्यस्य विशस्वन्तां भास्करं भुवनेश्वरां सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुर्धरः कालो यमः सोमो ह्यमां पतिः पितरो वशवः साध्या हसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डशुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथी प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः ज्योतिर्गणानां पतै दिनाधिपतै नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय। रुचये लोकसाक्षिणे नाशयत्येष वै भूतां तदेव सृजति प्रभुः। पायत्येषा तपत्येषा वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवद निरीक्ष रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम्। दैवतैष समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनाम्। येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनाम्। जयावहं जपे नित्यं अक्षयं परमं शिवाम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनां चिन्ताशोकप्रशमनां आयुर्वर्धनमुत्तमां रश्मिमन्तं समुद्यन्तां देवासुरनमस्कृतां पूज्यस्य विशस्वन्तां भास्करं भुवनेश्वरां। सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः। पितरो वशवः साध्या हसनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड शुभान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः। धनवृष्टिरपामित्रो विन्दवीथी प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः। नक्षत्रग्रहताराणां मधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतां तदेव सृजति प्रभुः। पायत्येषा तपत्येषा वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु पृच्छेषु कान्तारेषु बहिषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्यैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवद निरीक्ष रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम्। दैवतैष समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनाम्। येन सर्वान् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनाम्। जयावहं जपे नित्यं अक्षयं परमं शिवाम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनाम्। चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम्। रश्मिमन्तं समुद्यन्तां देवासुरनमस्कृताम्। पूज्यस्य विशस्वन्तां भास्करं भुवनेश्वराम्। सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः। पितरो वशवः साध्या हसनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्-यजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथी प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः नक्षत्रग्रहताराणाम् मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतां तदेव सृजति प्रभुः। पायत्येषा तपत्येषा वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्यैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराच्चम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवद निरीक्ष रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम्। दैवतैष समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनाम्। येन सर्वान् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनाम्। जयावहं जपे नित्यम् अक्षयं परमं शिवाम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनाम्। चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम्। रश्मिमन्तं समुद्यन्तां देवासुरनमस्कृताम्। पूज्यस्य विशस्वन्तां भास्करं भुवनेश्वराम्। सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः। पितरो वशवः साध्या हसनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डशुभान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः। नक्षत्रग्रहताराणां मधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे। नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतां तदेव सृजति प्रभुः। पायत्येषा तपत्येषा वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु पृच्छेषु कान्तारेषु भयेषु च। कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवद निरीक्ष्य रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम्। दैवतैः समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनाम्। येन सर्वान् नरीन् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनाम्। जयावहं जपे नित्यं अक्षयं परमं शिवाम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनाम्। चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम्। रश्मिमन्तं समुद्यन्तां देवासुरनमस्कृताम्। पूज्यस्य विशस्वन्तां भास्करं भुवनेश्वराम्। सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः। पितरो वशवः साध्या हसनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डशुभान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः। नक्षत्रग्रहताराणां मधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे। नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेषा तपत्तेषा वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु बहिषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामस्सु प्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवर निरीक्ष्य रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम्। दैवतैष समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनाम्। येन सर्वान् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनाम्। जयावहं जपे नित्यं अक्षयं परमं शिवाम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनाम्। चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम्। रश्मिमन्तं समुद्यन्तां देवासुरनमस्कृताम्। पूज्यस्य विशस्वन्तां भास्करं भुवनेश्वराम्। सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः। पितरो वशवः साध्या हसनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डशुभान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखयजुः सामपारगः। धनवृष्टिरपामित्रो विन्दवीथी प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः। नक्षत्रग्रहताराणां मधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतां तदेव सृजति प्रभुः। पायत्येषा तपत्येषा वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवर निरीक्ष्य रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम्। दैवतैष समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनाम्। येन सर्वान् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनाम्। जयावहं जपे नित्यं अक्षयं परमं शिवाम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनाम्। चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृताम्। पूज्यस्य विशस्वन्तं भास्करं भुवनेश्वराम्। सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः। पितरो वशवः साध्या हसनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्तोमाग्निः त्वष्टा मार्तण्ड शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक् सामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः नक्षत्रग्रहताराणाम् मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतां तदेव सृजति प्रभुः। पायत्येषा तपत्येषा वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु पृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्येनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराच्चम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवर निरीक्ष रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम्। दैवतैष समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्रा मगस्थो भगवास्तदा। राम राम महाबाहो शृणु गुह्यं सनातनाम्। येन सर्वान् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनाम्। जयावहं जपे नित्यं अक्षयं परमं शिवाम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनाम्। चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम्। रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूज्यस्य विसस्वन्तां भास्करं भुवनेश्वरां सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वशवः साध्या रचनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डशुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभौद्भवः नक्षत्रग्रहताराणां मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेषा तपत्तेषा वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु पृच्छेषु कान्तारेषु बहिषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्यैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्त्वा तथागस्त्यो जगां च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा। धारयामः सुप्रीतो राघवः प्रयात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवद निरीक्ष रामं मुदितमना परमं प्रहर्षमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीआदित्याय नमः।